नमस्ते अस्तु संस्मरे बाहुभ्यां तदे नमः ध्यान एष शिवनमा शिवं हन्त्याज प्रणाम पतये नमो नमः रोहिताय भवन्तये वारिवत्कृतायोषधीनां पतये नमो नमः पुत्रैर्घोषाय कन्दयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्मनां पतये नमः नमस्तहमानाय व्याधीनां पतये नमो नमः कुम्भानेभ्यः प्रतिधानेभ्यश्च वो नमो नमः यच्छद्धाविद्भ्यश्च वो नमो नमः स्यद्धाविद्भ्यश्च वो नमो नमः आसीनेभ्यश्च वो नमो नमः स्वपद्योजागभ्यश्च वो नमो नमः शिष्टभ्यश्च वो नमो नमः सभाभ्यश्च सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः रुद्राय नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय पृथिवे च व्यब्दगेशाय नमः सहस्राक्षाय च शतन्वते च नमो गिरिशाय च विष्टाय च नमो मेढुष्टमाय च शुभते च नमो वराय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च ब्रह्मणे च अग्र्याय च प्रथमा